श्रीकुलदेवी अर्चना स्तोत्रम्। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम् अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने। नमस्ते सर्वलोकानां वन्दे कुलमातृके। नमामि त्वां कुलाधीशां पुष्पगन्धैरलङ्कृताम्। अर्चयामि महादेवीं भक्तिभावसमन्वितः। चन्दना गुरुकस्तूरी गन्धयुक्तैः सुशोभितां पूजयामि जगन्मातर्नमस्ते कुलदेवते। माल्यैः पुष्पैः सुगन्धाढ्यैर्धूपदीपसमन्वितैः अर्चितां योगिभिर्नित्यं नमस्ते कुलनायिके। हृदयाम्भोजमध्यस्थां ज्ञानदीपप्रकाशिनीं भक्त्या सम्पूजयाम्यद्य नमस्ते परमेश्वरी। नानारत्नसमायुक्तैर्भावपुष्पैः सुशोभिताम् अर्चितां सिद्धसङ्घैश्च नमस्ते कुलदेवते। वेदमन्त्रसमायुक्तं स्तोत्रगीतं मनोहरं गृहाण परमेशानि नमस्ते कुलमातृके। भक्तानां मानसं पुष्पं श्रद्धारूपं मनोहरं तदर्पयामि ते देवे नमस्ते कुलदेवते। आवाह्य हृदये नित्यं पूजयामि पुनः पुनः। प्रसीद परमेशानि नमस्ते कुलनायिके। अर्चनां मे गृहाणाद्य करुणापूर्णलोचने। नमस्ते सर्वलोकानां वन्दे कुलमातृके। श्रीकुलदेवी अर्चना स्तोत्रं कुलदेव्यार्पणमस्तु।